ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तदेकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य प्रकरणस्य समासाश्रयविधिप्रकरणे भवामः। तस्य नवदशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः सुषामादिषु च इति सूत्रं पठितम्। तत्र सुषामादिषु च इत्यस्मिन् सूत्रे सस्य मूर्धन्यः भवति इति सूत्रार्थः दृष्टः। सुषामादिगणपठिताः शब्दाः अपि अस्माभिः दृष्टाः। सुषामा, सुषन्धिः इत्यादीनि रूपाणि कानिचन दृष्टानि। तदनन्तरम् एति संज्ञायामगात् इति सूत्रमादाय विचारः कृतः। तत्र च काशिकाग्रन्थालोडनपूर्वकम् अपि अस्य ग्रन्थस्य गणसूत्रत्वेन पाठः वा अष्टाध्यायीसूत्रत्वेन पाठः वा इति अस्माभिः तत्र विचारः कृतः। एवञ्च सूत्रपाठत्वेन अपि अस्य पाठः दृश्यते। नाम एतत् सूत्रद्वयस्य अस्य अग्रिमस्य च सूत्रस्य। अतः तत्र उभयथापि अस्माभिः विचारः विहितः। प्रकृते तु तत्र वयम् अष्टाध्यायीपाठत्वेनपि पश्यन्तः स्मः संख्यां सूत्रात् अग्रे। गणसूत्रत्वेन अपि तत्र पाठः नाम संख्यानिर्देशः दृश्यते अत्र मूले। तत्र उभयत्रापि पाठे तु स्वारस्यं किमपि नास्ति इति अस्माभिः विस्तरेण ज्ञातमेव। भवतु, इदानीं वयम् अग्रिमं सूत्रं पठामः। एवञ्च समासाश्रयविधिप्रकरणस्यास्य 20 एषः पाठः भवति आरब्धः। तत्र सूत्रम् अस्ति नक्षत्राद्वा इति। नक्षत्राद्वा इति सूत्रकथनवेलायां व्याख्याता तु एतावदेव कथयति स्पष्टं, नाम नास्ति अत्र क्लेशः इति। परन्तु अस्माभिः तु सर्वमपि विचारणीयं यद्मूले अस्ति तद्। नक्षत्रात् इति पञ्चमी विभक्तेः एकवचनं भवति। वा इति अव्ययपदं भवति। एतत् सूत्रं प्रति गतसूत्रम् एति संज्ञायामगात् तस्य अनुवर्तनं भवति। तत्र सहे साडस्सः इत्यस्मात् सः इति अनुवर्तते। इणकोः इत्यस्य अनुवर्तनं वर्तते। नुं विसर्जनीयषर्व्यवायेऽपि अपदान्तस्य मूर्धन्यः संहितायाम् एते सर्वेपि आयान्ति। ततश्च अत्र सूत्रार्थः द्रष्टव्यः। मूले अस्ति सूत्रार्थः एति सस्य, नाम तादृशस्य सस्य यस्मात् सवर्णात् परतः एत् इति भवति। एति सस्य संज्ञायां, नाम संज्ञायां गम्यमानायां, यतः गतसूत्रं समग्रमपि अत्र अनुवर्तते खलु। संज्ञायाम् अगकारात् मूर्धन्यः वा, नाम अगकारात् परतः विकल्पेन मूर्धन्यादेशः भवति इति तत्र उच्यते। एवं किल, विकल्पः अस्ति तावदेव, अन्यत्तु सर्वं कार्यं पूर्वदेव। एवं किल, नाम तत्र सुषामादिगणविषये एव एषा व्यवस्था वस्तुतः।
एति संज्ञायाम् अगात् इति वा अथवा नक्षत्राद्वा इति वा इति। यतः तत्र विद्यमानः यदि कोऽपि नक्षत्रवाचकः शब्दः, तर्हि तत्र विकल्पेन ततः परस्य सकारस्य षत्वं विकल्पेन भवतु एतदर्थम्। उदाहरणं रोहिणीषेणः इति, रोहिणीसेनः इति वा इति। तत्र रोहिणीषेणः इति गणपाठे अपि दृश्यते पाठः। यद्यपि सुषामादिषु च इत्यनेन सिद्धिः स्यात्, परन्तु अत्र विकल्पार्थम् इदम् उच्यते। अतः कथं विग्रहः तत्र कर्तव्यः इति चेत् तदेव रोहिणीसेना यस्य। रोहिणी इति वर्णवाचकः अपि शब्दः भवति, नक्षत्रवाचकस्तु अस्ति एव। अतः नक्षत्रवाचकात् तस्मात् शब्दात् तदेव बहुव्रीहिसमासः प्रातिपदिकसंज्ञा सुब्लुक् इत्यादिकं सर्वं विधाय रोहिणीसेना इति अस्माकं सविधे लभ्यते। समीचीनं। ततः अत्र यद्यपि स्त्रियाः पुंवद्भाषपुंसकादनुं स्त्रियामपूर्णीप्रियादिषु इत्यनेन पुंवद्भावः प्राप्तः भवति, परन्तु संज्ञापूरण्योश्च इत्यनेन तत्र निषेधः अवगन्तव्यः। कस्य? पुंवद्भावस्य। समीचीनम्। यतः रोहिणी काचित् संज्ञा नक्षत्रविशेषस्य काचित् संज्ञा वर्तते इति कृत्वा ततः को स्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः। ततः पूर्वमत्र तदेव ह्रस्वः कर्तुं शक्यते। रोहिणीसेन इति लभ्यते। रोहिणीसेन इत्यवस्थायां सेन इत्यत्र यः सवर्णः वर्तते तस्य सवर्णस्य षत्वं भवति। केन? नक्षत्राद्वा विकल्पेन भवति। अतः रोहिणीषेण इत्यवस्थायां तत्र अट्कुप्वाङ्नुं विवायेऽपि इत्यनेन षत्वे सति रोहिणीषेण इति एकः प्रयोगः, यत्र तु सत्त्वं न भवति, नाम सकारस्य षकारादेशो न भवति, तत्र तु रोहिणीसेन इत्येव लभ्यते। समीचीनम्। अतः रोहिणीसेनः इति सिद्धं भवति। आम्, अग्रे किं कथयति? रोहिणीसेनः इत्यत्र सेन इत्यस्य नकारस्य णत्वं न भवति। कुतः? यतः तत्र मध्ये नाम तत्र नैमित्तिकं निमित्तं किमपि नास्ति। पूर्वं तु षत्वेन षकारः लब्धः, अतः षकारात् परस्य नकारस्य णत्वं भवति। अधुना तु षकारः नास्ति, सकारः एव अस्ति, अतः णत्वमपि न भवति इति। न च रोहिणीसेन इत्यत्र रोहिणी इत्यत्र विद्यमानं रेफं निमित्तीकृत्य तत्र नकारस्य णकारः भवतु इति नास्ति। कुतः? यत् रोहिणीसेनः इति तत्र अखण्डपदत्वं न भजते, खण्डपदत्वम् इदं भजते। कुतः? अत्र पदद्वयं वर्तते इति। अखण्डपदत्वमपि स्यात् यदि, तर्हि णकारेण व्यवधाने सति नकारस्य णकारः न भवति। परन्तु अखण्डपदत्वमेव अस्य नास्ति इति कृत्वा अत्र सुतरां सेनः इत्यस्य नकारस्य णत्वं न शङ्क्यं। रोहिणीषेणः इत्यत्र तु णत्वं भवत्येव तस्मिन्नेव पदे, नाम सेना इत्यस्मिन्नेव पदे सकारस्य षत्व विधानानन्तरं णत्वस्य प्राप्तेः इति। समीचीनम्। अस्तु। ततः कथयति अगकारात् किं? शतभिषक्सेनः। साक्षात् तत्र अस्माभिः विश्वक्सेनः इत्यत्र यादृशः विचारः तादृशः विचारः अत्रापि कृतः। तत्र शतभिषक्सेनः इत्यत्र शतभिषक्सेना अस्य एवं विग्रहः क्रियते। तत्र शतभिषज् इति नक्षत्रवाचकत्वं भजते वा इति तु तत्र ज्योतिषप्रपञ्चं द्रष्टव्यं, ज्योतिषप्रपञ्चः द्रष्टव्यः।
तथापि वयं रूपसिद्धिमादौ कुर्मः तदेव शतभिषक् सेना अस्य इति विग्रहः शतभिषज् जकारान्तः तत्र वर्तते शतभिषज् सु सेनासु इति अलौकिकविग्रहः प्रातिपदिक बहुव्रीहि समासः प्रातिपदिकसंज्ञा सुबलुक् शतभिषज् सेना इति लभ्यते ततः जकारस्य कुत्वेन तत्र गकारः लभ्यते गकारस्य यथा विश्वक्सेना इत्यत्र तद्वत् गकारस्य तत्र चर्त्वात् पुनः ककारः लभ्यते विश्वक्सेना इति लभ्यते समीचीनम् अतः अत्रापि यः लब्धः अत्रापि ककारः यः अस्माभिः नाम चर्त्वेन यः ककारः कृतः सः ककारः तत्र नक्षत्राद्वा इति सूत्रदृष्ट्या नास्ति एव त्रिपाद्यामपि पूर्वं प्रतिपरशास्त्रस्य असिद्धत्वम् इति खलु अतः सः विहितं ककारन्न पश्यति गकारं तु पश्यति कुत्वविधायकं यतः ततः पूर्वं वर्तते अतः गकारान्तता वर्तते शतभिषग् इत्यस्य कस्य दृष्टौ नक्षत्राद्वा इत्यस्य दृष्टौ अतः अगात् इति यद् अनुवृत्तं गतसूत्रात् तस्य अत्रापि प्रवृत्त्या अत्र शतभिषक् सेना इत्यत्र नक्षत्राद्वा इति सूत्रदृष्ट्या शतभिषग् सेना इति गकारस्य एव तत्र उपस्थित्या तत्र ततः परस्य सेना इत्यस्य सकारस्य षत्वं न भवति इति अतः अगकारात् परस्य सकारस्य एव तत्र षत्वं भवति यथा रोहिणीषेणः इत्यादिषु अस्माभिः दृष्टम् कथयति अग्रे आकृतिगणोऽयं नाम सुषामादिगणः यः वर्तते सः आकृतिगणः वर्तते नाम सुषामादि गणविषये एव खलु एषा व्यवस्था का एति संज्ञायाम् अगात् अपि च नक्षत्राद्वा कुतः यतः गणसूत्रत्वेन अपि उभयोः पाठः दृश्यते इत्युक्तमेव खलु अतः साक्षात् सुषामादिगणसम्बन्धः अनयोः सूत्रयोः भवति अतः आकृतिगणः नाम तदेव अत्र अन्येपि एवं जातीयाः षत्वयुक्ताः प्रयोगाः ये वर्तन्ते ते अत्र अन्तर्भावयितुं शक्यन्ते इति अर्थः एवञ्च अत्र समासाश्रितं षत्वम् अत्र एतैः तत्र त्रिचतुर्भिः सूत्रैः उक्तम् यद्यपि णत्वविषयः एषः परन्तु षत्वविषयः एषः तथापि समासाश्रयः अस्य षत्वस्य वर्तते इति कृत्वा समासाश्रयविधिप्रकरणे एतानि षत्वविधायकानि सूत्राणि अत्र उपात्तानि इदानीं भवतां तदेव एषापि स्पष्टता जायमाना स्यात् यत् किमर्थम् अस्य प्रकरणस्य अर्थः समासाश्रयविधिप्रकरणम् इति भवति इति समीचीनम् अस्तु ततः अग्रे इदानीं कुत्र प्रविशन्नस्ति ग्रन्थकारः तद् अस्माभिः अस्ति द्रष्टव्यम् तत्र पुनः इदानीं षष्ठाध्यायस्य तृतीयं पादं प्रति आगच्छति एवं वा न वा ततः पूर्वम् अस्माभिः कानिचन सूत्राणि पठितानि अपि आसन् षष्ठाध्यायस्य तृतीयपादस्य इमानि कानि दृग्दृशु वतृषु इदं किमौरीष्की आसर्वनाम्नः इत्यादीनि पठितानि ततः अग्रे विद्यमानानि यानि सन्ति कानिचन तानि क्वचित् पठितानि क्वचित् पठिष्यन्ते कानिचन पठितानि कानिचन पठिष्यन्ते यथा द्व्यन्तरूपसर्गेभ्योपयीत् ऊदनोर्देशे इति इतः पूर्वं विद्यमानानि अस्माभिः सूत्राणि क्वचित् पठितानि सन्ति इदानीं तत्र
अग्रिमं सूत्रं पठ्यते। तस्मिन्नेव प्रकरणे नवनवतितमं सूत्रं तत्र भवति। तच्च सूत्रम् इत्थं भवति। सूत्रं पठामि। अषष्ठ्यतृतीयास्थस्यान्यस्य दुगाशीराशास्था स्थितोत्सुकोतिकारकरागच्छेषु इति पदपरिचयम् आदौ कुर्मः। अषष्ठ्यतृतीयास्थस्यान्यस्य इति एकं पदं वर्तते। नैव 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 अषष्ठ्यतृतीयास्थस्य इति एकं पदं वर्तते षष्ठीविभक्तेः एकवचने। ततः द्वितीयं पदं भवति अन्यस्य इति षष्ठीविभक्तेः एकवचने एव तदपि। तदनन्तरं तृतीयं पदं भवति दुक् इति। दुक् इति प्रथमाविभक्तेः एकवचने। तदनन्तरं दुगाशीराशास्था स्थितोत्सुकोतिकरागच्छेषु दुगाशीराशास्था स्थितोत्सुकोतिकारकरागच्छेषु इति सप्तमीविभक्तेः बहुवचनान्तः प्रयोगः भवति। समीचीनम्। इदानीं समासः यत्र वर्तते सूत्रगतपदेषु तस्य विग्रहं पश्यामः। आदौ अषष्ठ्यतृतीयस्य इति पश्यामः। तत्र न षष्ठी अषष्ठी। समीचीनं। न तृतीया अतृतीया। उभयत्रापि नञ् तत्पुरुषसमासः वर्तते। न षष्ठी अषष्ठी न तृतीया अतृतीया। तदनन्तरम् अषष्ठी च अतृतीया च अषष्ठ्यतृतीये। समीचीनम्। अषष्ठी अतृतीया अनयोः यणसन्धिः वर्तते। अषष्ठी च अतृतीया च अषष्ठ्यतृतीये तयोः तयोः तिष्ठति इति। नाम तयोः कयोः? अषष्ठ्यतृतीययोः तिष्ठति इति अषष्ठ्यतृतीयास्थः। अवगम्यते खलु? अषष्ठ्यां यः तिष्ठति सः अषष्ठीस्थः। अतृतीयायां तिष्ठति यः सः अतृतीयस्थः। उभयोः यः तिष्ठति अथवा उभयोः तत्र आहत्य यदा निर्देशः क्रियते तदा अषष्ठ्यतृतीययोः तिष्ठति यः सः अषष्ठ्यतृतीयास्थः इति तत्र उच्यते। तस्य अषष्ठ्यतृतीयस्थस्य एवं तत्र विग्रहः ज्ञातव्यः षष्ठीविभक्तेः एकवचने अस्य विद्यमानस्य अस्य पदस्य। इतरेतरद्वन्द्वगर्भतत्पुरुषसमासः एषः भवति इति। अस्तु। अग्रे अन्तिमं पदं दृष्टं खलु अस्माभिः। अन्तिमं पदं वर्तते आशीराशास्था स्थितोत्सुकोतिकरागच्छेषु इति। तत्रत्यः विग्रहः ज्ञातव्यः। तत्र आशीश्च आशा च आस्था च आस्थितश्च उत्सुकश्च ऊती च ऊतिश्च कारकश्च रागश्च छश्च। आशीराशास्था स्थितोत्सुकोतिकारगरागच्छाः तेषु। आशीराशास्था स्थितोत्सुकोतिकारगरागच्छेषु इति अत्र इतरेतरयोगद्वन्द्वः समासः वर्तते। एवञ्च इत्थमस्माभिः अत्र पदविभागः दृष्टः। अनुवर्तनं कस्य इति चेत् उत्तरपदाधिकारे इदं पठितम्। अतः अलुगुत्तरपदे इत्यस्मात् उत्तरपदे इत्यस्य अनुवर्तनं भवति इत्यर्थः। समीचीनं। ततः
इदानीं व्याख्यानम् अनुसरामः, सूत्रार्थं च द्रक्ष्यामः, व्याख्याता किं कथयति तत् पश्यामः। अषष्ठ्याम् अतृतीयायां च परतः तिष्ठति इति अषष्ठ्यतृतीयास्थः एवं किल। तस्य अषष्ठ्यतृतीयान्तस्य इत्यर्थः। कथयति अषष्ठीतृतीयास्थस्य इत्येव सिद्धे नैन्द्वयोपादानं स्पष्टार्थम्। नाम अषष्ठीतृतीयास्थस्य इति खलु वक्तुं शक्यते स्म। नयः सम्बन्धः उभयत्र भवति स्म। द्वन्द्वादौ श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते। अतः नयः सम्बन्धः उभयत्र यदि भवति स्म तर्हि किमर्थम् अषष्ठी अतृतीया इति उभयत्रापि नयद्वयं कुतः पठितम् इति चेत् स्पष्टतार्थम् इत्येतदर्थं पठितम् इत्यर्थः। अपि च प्राक्तनपङ्क्तौ किमुक्तम् अषष्ठ्यां तृतीयायां च परतः तिष्ठति इति। नाम तृतीयायां परतः अथवा तत्र अषष्ठ्यां परतः अथवा अतृतीयायां परतः तिष्ठति यः सः अषष्ठ्यतृतीयास्थः इति। अस्य विग्रहस्य स्वारस्यम् इतोपि उदाहरणेषु स्पष्टी भविष्यति। नाम तृतीया यदा परतः, नाम षष्ठी यदा परतः न भवति अथवा तृतीया यदा परतः न भवति तादृशविभक्तौ तिष्ठति यः सः अषष्ठ्यतृतीयास्थः इति। सः कः यः तिष्ठति तत्तु उदाहरणेषु स्पष्टी भविष्यति। अग्रे कथयति आशीरादिष्विति आशीः आशा आस्था आस्थित उत्सुक ऊति कारक राग छ इत्येतेषु इत्यर्थः। तच्च अस्माभिः पूर्वं विग्रहः अपि कृतः, व्याख्यात्रापि स्पष्टतया उक्तम्। अग्रे कथयति दुःखिककारः इति उकारः उच्चारणार्थः। ककारस्य इति संज्ञा भवति दुक् इत्यत्र, उकारस्तु उच्चारणार्थः वर्तते। ततः अग्रे उच्यते कित्वात् अन्तावयवः। दुक् अस्ति कित्, अतः कित्वात् अस्य अन्तावयवत्वं परिगण्यते इत्यर्थः। अग्रे कथयति अन्यदाशीः इत्यादयः कर्मधारयाः इति। तत्र उदाहरणानि यानि सन्ति उपरि, इदानीम् उदाहरणेषु प्रविशामः। तत्र किमुदाहरणमुच्यते? प्रथमम् उदाहरणमुच्यते अन्यदाशीः इति। तत्र अन्याचासौ आशीः च इत्युच्यते। वनव इति विग्रहः, तत्र कर्मधारयः कर्तव्यः, तदेव व्याख्यात्रा उक्तं किम्। अन्यदाशीः इत्यादयः कर्मधारयाः, नाम धारय सम्पन्नाः इमानि अत्र उदाहरणानि कर्मधारय समास निष्पन्नानि इमानि भविष्यन्ति इत्यर्थः। अस्तु, तर्हि प्रथमम् उदाहरणं साधयामः। तत्र अन्यदाशीः अपि च तदेव आशिराशास्था इत्यादिपदे कारकरागच्छेषु इत्यादिपदे या सप्तमी, सा सप्तमी निमित्तसप्तमी, नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा अत्र आगत्य उपतिष्ठते इत्यर्थः। अस्तु, तर्हि अन्या चासौ आशीः च, आशिस् इति शब्दः स्त्रीलिङ्गे, अतः अन्या चासौ आशीः च इति विग्रहे तत्र अन्यासु आशिस्सु इति अलौकिकविग्रहे च विशेषणं विशेषेण बहुलं, यतः आशिस् इत्यस्य अन्या इति शब्दः यः वर्तते सः विशेषणशब्दः भवति। अतः तदेव प्रातिपदिकसंज्ञा सुब्लुक्, समासानन्तरं प्रातिपदिकसंज्ञा सुब्लुक् अन्या आशिस् इति अवशिष्यते। समीचीनं। ततः परं
पुंवतकर्मधारयजातीयदेशीयेषु इत्यनेन सूत्रेण अन्या इति शब्दः यः वर्तते तस्य पुंवतभावः भवति। तत्पुरुषे अस्माभिः तत् सूत्रं विस्तरेण पठितमेव। अतः अन्य आशिस् इति लभ्यते। अन्य आशिस् इत्यवस्थायां यत् सूत्रमस्माभिः पठ्यमानं वर्तते अषष्ठ्यतृतीयास्थस्यान्यस्य दुगाशीराशास्था स्थितोत्सुकोतिकारकरागच्छेषु इत्यनेन तत्र दुगागमः भवति। नाम एषु परेषु तर्हि आशिस् शब्दः परतः अस्ति एव, परन्तु दुगागमः कस्य अषष्ठ्यतृतीयास्थस्य। तर्हि अत्र अन्या इति यत् पूर्वपदं वर्तते तद् अषष्ठ्यस्थं वर्तते वा इति द्रष्टव्यम्। इति चेत् सत्यम् अस्ति एव, अत्र षष्ठीविभक्तिः नास्ति एव। अतृतीयास्थं वर्तते वा इति चेत् सत्यम्, अतृतीयास्थम् अपि वर्तते एव, अत्र तृतीयाविभक्तिः अपि नास्ति। अत्र तु प्रथमाविभक्तिः वर्तते, अन्या चासौ आशीः च इति। समीचीनं। तदनन्तरम् अत्र अन्य दुगागमः कृतः, का स्थितिः जाता? अन्य द आशिस् अन्यदाशिस् इति सिद्ध्यति। अन्यदाशिस् इत्यवस्थायां सुप्रत्ययः अन्यत् आशिस् अन्यदाशिस् इत्यवस्थायां तदेव ससजुषोरुः इत्यनेन सकारस्य रुत्वम्। आदौ तु सुप्रत्ययः सु इति प्रत्ययः आगच्छति। अन्यदाशिस् सु ससजुषोरुः इत्यनेन सकारस्य स्थाने आदौ तु हल्ङ्यादिना सोर्लोपः। किमवशिष्टम्? अन्यदाशिष्। तत्र ततः अन्यदाशिस् इत्यवस्थायां सकारस्य रुत्वम्। अन्यदाशिरु र इति अवशिष्यते। अन्यदाशिर् ततः रोरुपधाया दीर्घ इकः इत्यनेन तत्र उपधादीर्घः भवति। अन्यदाशीर् ततः रेफस्य विसर्गः भवति, खरवसानयोर्विसर्जनीयः इत्यनेन, अतः अन्यदाशीः इति तत्र सिद्ध्यति प्रयोगः। तत्र हलन्तपुल्लिङ्गप्रकरणे हलन्तस्त्रीलिङ्गप्रकरणे तत्र एषा स्वादि नाम इदं स्वादिकार्यं यद् वर्तते तत्र अस्माभिः इतोपि विस्तरेण पठितम् अस्ति, वयं जानीमः। अस्तु, अग्रिमं तत्र अस्ति द्रष्टव्यम् उदाहरणम्। अन्यः शब्दः कः वर्तते परतः? आशा इति द्वितीयः शब्दः वर्तते आशा। प्रथमः आशिस् इति आसीत्, अतः आशा इति अपरं वर्तते। तत्र विग्रहः कथम्? अन्या चासौ आशा च। मूले अपि उदाहरणमिदम् उक्तं वर्तते, अन्यदाशा इति। अतः तत्रापि पूर्ववत् विशेषणं विशेषेण बहुलम् इत्यनेन समासः, प्रातिपदिकसंज्ञा सुब्लुक्। तत्र अन्या आशा इत्यवस्थायां पुंवद्भावः अन्य आशा इति लभ्यते। ततः अत्र पठ्यमानेन सूत्रेण अषष्ठ्यतृतीयस्य इत्यादिना सूत्रेण दुगागमः अन्य द आशा मेलनेन अन्यदाशा इति लभ्यते। अन्यदाशा इत्यत्र तदेव सुप्रत्ययः, तस्य हल्ङ्यादिना लोपः, अन्यदाशा इति तत्र प्राप्तं भवति। समीचीनम्। अन्यत् उदाहरणं पश्यन्तु। अग्रे किम् उदाहरणं वर्तते? अन्यदास्था इति वर्तते। व्याख्याता विग्रहान् सर्वेषाम् अत्र चर्चां न कृतवान्। सः उक्तवान् अन्यदाशिरित्यादयः कर्मधारयाः वर्तन्ते इति। तर्हि किं सर्वेषामपि कर्मधारयत्वं सङ्गच्छते वा? तद्द्रष्टव्यम्। अस्तु, अग्रिमम् उदाहरणं किं वर्तते? अन्यदास्था। अत्रापि शक्यते अन्या चासौ आस्था च अन्यदास्था, अथवा अन्यस्मिन् आस्था अन्यदास्था, एवमपि विग्रहः शक्यते। अतः अत्र कर्मधारयः यदि, तर्हि पूर्ववदेव तत्र समासः विग्रहादिकं कर्तुं शक्यते। सप्तमी तत्पुरुषः यदि आश्रयणीयः तर्हि तु तत्र
सप्तमी शौण्डैः इत्यत्र योगविभागात् तत्र सप्तमी समासः साधनीयः। अस्तु, कथञ्चिदपि समासे स्वीकारे अन्या आस्था इति लभ्यते। पूर्ववत् पुंवद्भावः अन्यशब्दस्य दुगागमः एतेन अषष्ठ्यतृतीय इत्यादिना सूत्रेण, अतः अन्य द आस्था मेलनेन अन्यदास्था इति भवति। सुप्रत्ययः तस्य हल्यादिना लोपः अन्यदास्था इति लभ्यते। अग्रिमः शब्दः कः वर्तते सूत्रे? आस्था आस्थित। आस्थित इति शब्दः वर्तते किल, तस्य उदाहरणं मूले उक्तम् अन्यदास्थितः। तर्हि अत्रापि विग्रहः यदि वक्तव्यः तर्हि व्याख्यात्रा तु यद्यपि उक्तमेव यत् कर्मधारयाः एते वर्तन्ते इति, तर्हि कर्मधारयत्वेन यदि सङ्गतिः कर्तव्या तर्हि अन्यश्चासौ आस्थितश्च इति वा तत्र अस्माभिः विग्रहः कर्मधारये कर्तव्यः। अथवा अन्यम् आस्थितः इति वा तत्र द्वितीया समासः, द्वितीया तत्पुरुषसमासः योगविभागेन वा वक्तव्यः। अतः आस्थितः नाम गतः अथवा प्राप्तः अथवा तत्र स्थितः इत्यपि अर्थः तत्र स्वीकर्तुं शक्यते। अतः तत्र समासानन्तरं प्रातिपदिकसंज्ञा सुब्लुकि सति तत्र अन्य आस्थित इत्यवस्थायाम् अन्य इत्यस्य दुगागमः भवति। अन्य द आस्थित, ततः अन्यदास्थित इति समस्तपदात् सुप्रत्ययः सस्य ऋत्वविसर्गे सति अन्यदास्थितः इति सिद्धं भवति। अग्रिमः शब्दः कः अस्ति सूत्रे? नाम आशिरादिषु अन्यः कः वर्तते इति चेत् उत्सुकशब्दः वर्तते। तत्र किम् उदाहरणं दत्तम्? अन्यदुत्सुकः इति। अस्यापि विग्रहाः बहुविधरीत्या भवितुमर्हन्ति। अन्यश्चासौ उत्सुकश्च, अथवा अन्यस्मिन् उत्सुकः, अथवा अन्यस्मै उत्सुकः इति विविधाः तत्र विग्रहाः भवितुम् अर्हन्ति। विविधेषु विग्रहेषु विविधेषु च समासेषु तत्र अन्य उत्सुक इति लभ्यते। ततः अन्य इत्यस्य दुगागमः तत्र अस्माभिः क्रियते। दुगागमे सति अन्य द उत्सुक इत्यवस्थायां मेलनेन तत्र अन्यदुत्सुकः इति प्रयोगः सिद्धः भवति। समीचीनं। ततः परम् अग्रे वयं अग्रिमं शब्दं पश्यन्तः स्मः सूत्रे। आशिरादिषु सः अस्ति ऊतिः इति। अतः तत्र विग्रहः कथम्? अन्या ऊतिः, अन्यदूतिः इति साधनीयं। मूले उदाहरणम् अन्यदूतिः इति उक्तं वर्तते। अतः अन्या चासौ ऊतिश्च। ऊतिः नाम तत्र कृतिविशेषः, विशेषेण तु अर्थापगमनाय कोशः द्रष्टव्यः। अस्तु, तर्हि अन्या चासौ ऊतिश्च इत्यवस्थायां तद् कर्मधारयः प्रातिपदिकसंज्ञा सुब्लुक् इत्यादिकं सर्वं विधाय अन्य ऊतिः इत्यत्र अन्य इत्यस्य दुगागमे सति अन्यद् ऊतिः मेलनेन अन्यदूतिः इति सिद्ध्यति इत्यर्थः। समीचीनम्। अग्रिमं वयं पश्यन्तः स्मः शब्दं सूत्रे कारक। तस्य उदाहरणं मूले दत्तं अन्यद्रागः। कारक नैव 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 कारक राग। तर्हि कारक ऊति, ऊति एतदनन्तरं कारक इति अस्ति खलु। कारक अनन्तरं राग इति अस्ति। तर्हि कारक इति उदाहरणं त्यक्तवान् मूले इति मम भाति। अस्तु, न इति मम पाठे अस्ति। एकवारम् अत्र पाठभेदः द्रष्टव्यः। अन्येषु पाठभेदेषु कारकशब्दः मध्ये अस्ति वा न वा इति एकक्षणम्। अन्यदास्था, अन्यदास्थितः, अन्यदुत्सुकः, अन्यदूतिः। अन्यत्रापि अन्यकारकः इति न दृश्यते, अन्यद्रागः इत्येव दृश्यते। अस्तु, तर्हि तद् अविशेषात् त्यक्तं स्यात् इति भावयामि। परन्तु यदा सर्वाणि उदाहरणानि सर्वाणि अत्र प्रदत्तानि किल प्रायशः, आम्, अन्यद्रागः, अन्यदीयः छ, सत्यं। तर्हि सर्वाणि यदि दत्तानि तर्हि इदम् एकं कुतः त्यज्यते? अतः
अङ्कन्या अत्र अन्यदूति एतदनन्तरं तत्र अन्यत् कारकः इति उदाहरणम् अन्यत् कारकः इति उदाहरणं तत्र अस्माभिः भवति लेखनीयं समीचीनं परन्तु नैव तस्मिन् विषये तु अग्रे विशेषः कश्चन वर्तते अतः नोक्तवान् तस्मिन् विषये अन्यः कश्चन विशेषः अग्रे वक्तव्यः अस्ति तत्र कारके छेचनायन्निषेधः इति अस्तु तद् अग्रे ज्ञास्यते अग्रे विशेषः अस्ति परन्तु सः किञ्चित् भिन्नः विशेषः अस्ति नाम तत्र इतोपि अस्माभिः किञ्चित् ज्ञातव्यं वर्तते अतः अग्रे अत्र वक्तव्यमस्ति इति कृत्वा एव अत्र नोक्तवान् सम्यक् समीचीनमेव तथापि अत्र वयम् अत्र उदाहरणस्य सिद्धिमपि कर्तुं शक्नुमः अन्यं करोति इति अन्यत् कारकः अत्र तदेव नाम उपपदसमासः आश्रयणीयः अन्यं करोति इति इत्यस्मिन् अर्थे तत्र अन्य इति उपपदे सति कृधातोः णुल् प्रत्यये सति अथवा कारकः इति आदौ एव संसाध्य अन्यस्य कारकः अन्यकारकः इति तत्र अपि नाम समासः कर्तुं शक्यते परन्तु षष्ठ्याः आश्रयणेन तत्र समासनिषेधः अपि चिन्तनीयः यदि उपपदसमासः अत्र स्वीकर्तव्यः तर्हि तु अन्यं करोति इति अन्यत् कारकः इति वा तत्र विग्रहः कर्तव्यः अस्तु समासप्रकाराः अत्र बहवः भवितुमर्हन्ति कस्मिंश्चिदपि युक्ते सङ्गते समासप्रकारे स्वीकृते अन्यकारक इति अस्माकं सविधे लभ्यते अतः तत्र अन्य इत्यस्य दुगागमः भवति अन्यद् कारक इत्यवस्थायां तत्र दुकः चर्त्वं भवति अतः अन्यत् कारक अन्यत् कारक अन्यत् कारक इत्यस्मात् तर्हि अन्यत् कारक इत्यस्मात् सुप्रत्यये सति अन्यत् कारकः इति सिद्ध्यति इत्यर्थः अग्रिमः शब्दः कः वर्तते राग इति शब्दः अतः तत्र अन्यः चासौ रागश्च अन्यद्रागः अथवा अन्यस्मिन् रागः इति वा विग्रहसङ्गतिः अथवा समाससङ्गतिः कथञ्चिदपि शक्यते अतः अन्यराग इति लब्धे तथा अन्यशब्दस्य दुगागमे सति अन्यद्रागः इति रूपं सिद्ध्यति अन्यद्रागशब्दात् स्वादिकार्याणि कृत्वा अन्यद्रागः इति सिद्ध्यति इत्यर्थः ततः अग्रे किमस्ति छ इति अस्ति खलु तत्र प्रयोगः कः उक्तः मूले किं रूपम् उक्तम् इति चेत् अन्यदीयः इत्युक्तं तर्हि तत्र विग्रहः कथं नाम तद्धितविषयः एषः अतः तद्धितगतः विग्रहः अत्र भविष्यति अन्यस्मिन् भवः एवं रीत्या विग्रहः अत्र भवति तत्र अन्यस्मिन् भवः इत्यस्मिन् अर्थे अन्य इत्यस्मात् शब्दात् गहादिभ्यश्च इत्यनेन सूत्रेण छ प्रत्ययः क्रियते अन्य छ इत्यवस्थायां छे परतः अत्र अन्य इत्यस्य दुगागमः भवति अन्य द छ ततः छ इत्यस्य स्थाने आयने ईनि यः फटखजगां प्रत्ययादीनाम् इत्यनेन सूत्रेण ईयादेशः अतः अन्यद् ईय मेलनेन अन्यदीय सुसस्य रुक्ते विसर्गे सति अन्यदीयः इति रूपं सिद्ध्यति समीचीनम् अस्तु इदानीम् अग्रे प्रत्युदाहरणं ददाति एवं किल मूले पश्यन्तु प्रत्युदाहरणविषये व्याख्यात्रा न चर्चा कृता सः अग्रिमं विषयं कथयिष्यति अस्तु वार्तिकविषये एव कथयिष्यति सः अतः प्रत्युदाहरणं वयं स्वयं पठामः किं कथयति अषष्ठीत्यादिकिम् एवं खलु तर्हि तत्र उच्यते अन्यस्य अन्येन वा आशीः इति अन्याशीः एव तत्र कश्चन निषेधः खलु उक्तः वर्तते सूत्रे किम् अषष्ठ्यतृतीयास्थस्य नाम अषष्ठीस्थस्य अपि च अतृतीयास्थस्य एव तत्र दुगागमः
अस्माभिः एतावता यानि कानि अपि उदाहरणानि यान्यपि उदाहरणानि एतावता साधितानि तेषु उदाहरणेषु अस्माकं यस्य दुगागमः कृतः सः न तु षष्ठ्यां विभक्तौ आसीत् न च तृतीयायां विभक्तौ आसीत्। समीचीनम्। अतः अत्र यदि षष्ठ्यां विभक्तौ अथवा सप्तम्यां विभक्तौ भवति सः तर्हि तु दुगागमः न भवति। तर्हि तत् स्थलं कीदृशं तद् दर्शयति। किम् अन्यस्य अन्येन वा आशीः, सा आशीः तु अन्याशीः इत्येव भवति, अन्यदाशीः इति न भवति। अन्याशीः इति यदि श्रूयेत तर्हि अवश्यं चिन्तनीयम् अत्र षष्ठीविभक्तिः अस्ति अथवा तृतीया विभक्तिः अस्ति इत्येव तत्र चिन्तनीयम्। समीचीनं। तर्हि अन्यस्य आशीः अन्याशीः इति अथवा अन्येन आशीः अन्याशीः इति वा तत्र अस्माभिः विगृह्यते इत्यर्थः। समीचीनम्। आम्, तर्हि अन्यस्य आशीः इत्यत्र षष्ठीविभक्तिः तत्र अस्ति, अतः अषष्ठीस्थस्य इति निषेधबलात् दुगागमः न भवति। एवमेव अन्येन आशीः एवं रीत्या विगृह्यमाणे तृतीयास्थस्य तत्पदं तृतीयास्थं तत्पदं वर्तते। किम् अन्येन इति, अतः तत्रापि अतृतीयास्थस्य इति प्रतिषेध इति निषेधबलात् दुगागमः न भवति। अतः अन्याचासौ आशीश्च पुंवदभावानन्तरं क्षन्तव्यः। अन्यस्य आशीः इति विग्रहे अन्येन आशीः इति वा विग्रहे तत्र नाम अन्य आशीस् इति लब्धे तत्र दुगागमः न भवति। अतः अन्याशिस् इत्यवस्थायां स्वादिकार्याणि सर्वाणि विधाय अन्याशीः इति प्रयोगं वयम् अत्र प्राप्नुमः। समीचीनम् इति सिद्ध्यति। ततः अग्रे अत्र कश्चन विशेषः उच्यते। प्रत्युदाहरणचिन्तनं तु कृतं। व्याख्याता तत्र कथेनस्ति नायन्निषेध इति, अर्थात् वार्तिकं पठनीयं। वार्तिकमुपरि किम् अस्ति? कारके छेचनायन्निषेधः इत्युच्यते। नाम कारकशब्दः पठितः खलु मूले एकः, तस्मिन् कारकशब्दे परतः अयन्निषेधः न प्रवर्तते इति। नाम तत्र कारकशब्दे परतः षष्ठ्यस्थस्यापि अथवा षष्ठ्यन्तस्यापि दुगागमः भवति। तृतीया अपि च तृतीयान्तस्यापि दुगागमः भवति। एवं छ प्रत्यये परतः षष्ठ्यन्तस्यापि दुगागमः भवति अथवा तृतीयान्तस्यापि दुगागमः भवति इति वार्तिकेन उच्यते। तत्र वार्तिकार्थं व्याख्याता अपि कथयन्नस्ति। पश्यन्तु, अषष्ठ्यतृतीयास्थस्य इति निषेधः कारकच्छयोर्नास्ति इत्यर्थः। नाम कारके परतः छ प्रत्यये च परतः इति एतद् विषयद्वयमपि यत् सूत्रे उक्तं, कारकशब्दः अपि तत्र पठितः, छ प्रत्ययोपि तत्र पठितः। अतः एतद् विषयद्वये परतः अथवा एतयोः द्वयोः परतः तत्र नाम दुगागमस्य यः निषेधः उक्तः सः निषेधः न प्रवर्तते। नाम षष्ठ्यां तृतीयायां च यः निषेधः उक्तः सः न प्रवर्तते इत्यर्थः। नाम षष्ठीस्थस्यापि तृतीयास्थस्यापि दुगागमः कारकशब्दे परतः छ प्रत्यये च परतः भवत्येव इति। तर्हि अग्रे कथयति भाष्योक्तम् इदं। नाम भाष्ये उक्तम् अस्ति इदम्, अतः तद् अत्र कथितवान्। अस्तु, तर्हि कथं तत्र उदाहरणं पश्यन्तु। अन्यस्य कारकः अन्यत् कारकः, षष्ठीसमासपक्षे अपि अत्र अन्यस्य कारकः अन्यत् कारकः इति विग्रहं प्रदर्श्य तत्र दुगागमः भवत्येव। एवं किल। कर्मधारयः अपि आश्रयितुं शक्यते। अन्यश्चासौ कारकश्च, तत्र तु दुगागमस्य कृते चिन्ता एव नासीत्, परन्तु वार्तिकद्वारा इदानीं
अन्यस्य इत्यत्र पश्यन्तु, अन्यस्य इति पदम् अत्र अन्यशब्दः यः वर्तते सः षष्ठीस्थः वर्तते, तत् षष्ठीस्थं वर्तते तत्पदम्, अतः तस्य दुगागमः वार्तिक बलात् भवत्येव, अतः अन्यस्य कारकः अन्यत् कारकः इत्येव। एवं किल। ततश्च तृतीयायामपि तत्र उच्यते किं नैव तृतीया अन्यस्य कारकः अन्यत् कारकः अन्यस्य अयम् अन्यदीयः, आम् छ प्रत्यये परतः उच्यते इदानीं, नाम अन्यस्य अयम् इत्यस्मिन् अर्थे तत्र छ प्रत्यये सति अपि तत्र अषष्ठ्यस्थस्य इति निषेधः न प्रवर्तते। अतः तत्र अन्यदीयः तत्रापि दुगागमः भवत्येव इति कथयति, छ प्रत्ययं साधयति, गहादेः आकृतिगणत्वात् छः इति, नाम गहादिभ्यश्च इति तद्धितप्रकरणे एकं सूत्रं पठिष्यते, एकः गणः पठिष्यते, तस्मिन् गणे सन्ति केचन शब्दाः, अतः सः गणः आकृतिगणः वर्तते, अतः तस्मिन् गणे अस्यापि शब्दस्य अन्तर्भावः यदि क्रियेत तर्हि अन्य इत्यस्मात् शब्दादपि छ प्रत्ययः सिद्ध्यति इत्यर्थः। समीचीनम्। अतः वार्तिके तत्र कारकशब्दे छे प्रत्यये च परतः दुगागमनिषेधः नास्ति इति अस्माभिः अत्र विशेषेण अवधानं कर्तव्यम्। समीचीनम्। अस्तु, दुगागमप्रपञ्चे एव वयं स्मः। दुगागमः कित् अस्ति, अतः अन्तावयवः भवति इति वयं जानीमः एव, तथैव च सर्वेषु उदाहरणेषु अस्माभिः साधितम्। इदानीं दुगागमप्रपञ्चे एव तत्र अग्रिमं सूत्रम् अस्माभिः अधुना पठ्यते। अग्रिमं सूत्रं भवति अर्थे विभाषा। अष्टाध्याय्यामपि इदमेव सूत्रं साक्षात् अग्रिमं सूत्रं भवति न वा? तत्र पदपरिचयं प्राप्नुमः। अर्थे इति सप्तम्यन्तं भवति, विभाषा इति प्रथमान्तं भवति, एवं किल। तत्र गतसूत्रात् अषष्ठ्यतृतीयास्थस्य अन्यस्य दुक् इति अनुवर्तते, उत्तरपदे इत्यस्य अधिकारस्तु वर्तते एव। कथयति अन्यस्य दुगिति शेषः। अपि च गतसूत्रे भवद्भिः उदाहरणम् अवधानं कृतं वा? दुगागमः कस्य? अन्य इति शब्दस्य एव, यथा अन्यस्य इति उक्तं खलु तत्र, अतः तस्य अनुवृत्तिः अत्रापि अस्ति। अतः गतसूत्रस्य उदाहरणेषु सर्वत्र पूर्वपदत्वेन अस्माभिः केवलः अन्यशब्दः एव दृष्टः, तस्य अनुवर्तनम् अत्रापि वर्तते। आम्, निमित्तं परिवर्तितम् इदानीं, नाम पूर्वं तु आशीरादयः आसन् निमित्तभूताः, नाम ते परतः अपेक्षिताः आसन्, परन्तु अधुना तु अर्थशब्दः परतः अपेक्षितः, एवं वा न वा? अतः अर्थशब्दे परतः इदानीम् अत्र दुगागमः कर्तव्यः। तदेव अतः एव व्याख्याता कथितवान् अन्यस्य दुगिति शेषः। तत्र विभाषा विकल्पेन भवति इत्यपि वक्तव्यम्। अर्थे परतः तत्र दुगागमः न प्राप्तः, अतः अप्राप्तविभाषा एषा। अस्तु, अतः अन्यश्चासौ अर्थश्च, एवं विग्रहः तत्र दर्शनीयः। विशेषणं विशेषेण बहुलम् इति कर्मधारयसमासः, प्रातिपदिकसंज्ञा सुबुलुक् अन्य अर्थ इत्यवस्थायाम् अर्थे परतः तत्र अर्थे विभाषा इत्यनेन सूत्रेण विकल्पेन दुगागमः, अतः दुकः पक्षे अन्यदर्थः इति सिद्ध्यति, दुगभावे अन्यार्थः इति सिद्ध्यति इत्यर्थः। एतावानेव विशेषः अत्र वर्तते। समीचीनम्।
अन्यस्मै अर्थः इत्यादीनि अपि इत्यादयः विग्रहाः अपि कर्तुं शक्यते। समाससङ्गतिः अत्र कथञ्चिदपि कर्तुं शक्यते। परन्तु तदेव अषष्ठ्यतृतीयास्थस्य इति अनुवर्तते इत्यपि तत्र वर्तते। अतः पूर्वपदम् अत्र षष्ठ्यन्त नाम अन्य इति शब्दः षष्ठ्यस्थः अथवा तृतीयास्थः न भवतु इति तदपि अवधानं कर्तव्यम्। अस्तु, एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अतः इतः परं वयम् अग्रिमं सूत्रं प्रविशन्तः स्मः। अग्रिमं सूत्रं वर्तते कोः कत्तत्पुरुषे ची इति। अतः तत्र कोः इति षष्ठीविभक्तेः एकवचनं भवति। समीचीनं। कत् कत् इति प्रथमाविभक्तेः एकवचनं भवति। ततः तत्पुरुषे तत्पुरुषे इति सप्तमीविभक्तेः एकवचनं भवति। अचि अचि इति सप्तमीविभक्तेः एकवचनं भवति। आहत्य कोः कत् तत्पुरुषे अचि एतानि चत्वारि पदानि अस्मिन् सूत्रे वर्तन्ते। अलुगुत्तरपदे इत्यस्मात् उत्तरपदे इत्यस्य अत्र अनुवर्तनम् अस्ति। अस्तु, किं कथयति व्याख्याता? कत् इति छेदः नाम कत् तत्पुरुषे नाम कत् पृथक् अस्ति, तत्पुरुषे इति पृथक् पदं वर्तते इत्यर्थः। शेषपूर्णेन सूत्रं व्याचष्टे इति नाम अपेक्षितं शिष्टं भागमेव आदाय नाम अवशिष्टं भागमेव आदाय सूत्रार्थ स्पष्टतां करोति इति व्याख्याति इति। किं कथयति? अजादावुत्तरपदे इति मूले द्रष्टव्यः सूत्रार्थः। अजादावुत्तरपदे नाम कोः नाम कु इति यः वर्तते शब्दः, तस्य स्थाने कः आदेशः भवति? कत् इति। एषः च अनेकाल् आदेशः, अतः समग्रस्य अपि कु इत्यस्य स्थाने भविष्यति। भवतु उदाहरणे स्पष्टी भविष्यति। अपि च तत्पुरुषे एव, अपि च कु एतस्मात् परतः अच अपेक्षितः। अजादिपदं किमपि अपेक्षितम्। अतः अजादावुत्तरपदे अचि इति श्रवणेन तत्र तदादिविधेः उपस्थित्या अजादौ इति अर्थः आयाति। नाम तादृशम् उत्तरपदं परतः अपेक्षितं यद् उत्तरपदम् अजादिः भवति इति। यस्मिन् विधिस्तदादावल्ग्रहणे सोऽपि विषयः अस्माकं पठितः, अतः वयं जानीमः। समीचीनम्। अग्रे कथयति शेषपूर्णेन सूत्रं व्याचष्ट न तज्जातम्। अग्रे उदाहरति किं? कदश्वः कदन्नम् इति। तर्हि तत्र कदश्वः इति उदाहरणं द्रक्ष्यामः। कुत्सितः अश्वः कदश्वः। अश्वाः कुत्सिताः अपि भवन्ति वा? सत्यं, बहु कुत्सिताः भवन्ति। विशेषेण ते ये सद्यः इदानीं युद्धे शत्रूणां पुरतः कथम् अस्माभिः उपस्थातव्यम् इति शिक्षणार्थं ये अश्वाः अधुनैव अस्माभिः गृहीताः वर्तन्ते अथवा गृहीतः यः अश्वः, सः तु बहु पीडयति। यः शिक्षकः भवति तं ताडयति सम्यक्तया। आदौ तु पादप्रहारादिभिः तस्य वशं न गच्छति। अतः तादृशसमये सः अश्वः कुत्सितः अश्वः इति वक्तुं शक्यते। अस्तु, तर्हि अथवा प्रकारान्तरेण अपि अश्वस्य कुत्सितत्वं गन्तुं शक्यते। कुत्सितः नाम दुष्टः अश्वः इति अर्थः। अस्तु, तर्हि कथं विग्रहः? कुत्सितः अश्वः कदश्वः इति विग्रहः। तर्हि अत्र कुत्सितार्थे कु इति स्वीक्रियते अलौकिकविग्रहे। कु इति अव्ययं। कु अश्व सु इत्यवस्थायां तत्पुरुषप्रकरणे अस्माभिः सूत्रं पठितं कुगतिप्रादयः। कुपुरुषः इति साधितमासीत् तद्वदेव कुपुरुषः इति तेन कुगतिप्रादयः इत्यनेन समासः प्रातिपदिकसंज्ञा सुबुलुक्
कु अश्व इति अवशिष्यते। कु अश्व इत्यवस्थायां कोः कत्तत्पुरुषे च इत्यनेन सूत्रेण कु स्थाने कदादेशः, कत् इति तकारान्तादेशः इत्यर्थः। परतः अश्व इति पदं वर्तते, तद् अजादिरपि वर्तते, अजादि अपि अस्ति। अतः तस्य नाम कु इत्यस्य स्थाने सर्वादेशत्वात् कत् इति आदेशः भवति। अतः कत् अश्वः इत्यवस्थायां कत् इत्यस्य तकारस्य झलाञ्जषोन्ते इत्यनेन जष्ट्वे सति कद् दकारः लभ्यते। अतः कद् अश्व कदश्वः इति सिद्ध्यति। एवमेव अग्रिमम् उदाहरणं दत्तं कदन्नम् इति। तत्रापि विग्रहः कथं, कुत्सितम् अन्नं कदन्नं, कु अन्न सु, तत्र कुगतिप्रादयः इति समासः, प्रातिपदिकसंज्ञा सुब्लुक्। अतः कु अन्न इत्यवस्थायां कोः कत्तत्पुरुषे चि तत्पुरुषः अस्ति इति कृत्वा कु स्थाने कदादेशः। अतः कत् अन्न पूर्ववदेव तत्र जष्ट्वं कद् अन्न कदन्न इति प्रयोगः सिद्ध्यति। कदन्न सु तस्य स्थाने अं कदन्नम् इति लभ्यते। समीचीनम्। ततः अग्रे किं कथयति तत् पश्यामः। उदाहरणं व्याख्याता कथयति कुगदिति समासः अस्माभिः दृष्टम्। अग्रे किं कथयति, तत्पुरुषे किं कूष्ट्रो राजा नाम कुत्सितः उष्ट्रः यस्य सः इति बहुव्रीहिः आश्रीयते। अतः बहुव्रीहि आश्रयणे तु कदादेशः न भवति, तत्पुरुषे एव अयं कदादेशः। समीचीनम्। अतः कुत्सितः उष्ट्रः यस्य सः कूष्ट्रः, तत्र तु कु उष्ट्र इत्यवस्थायां तदेव समासः, प्रातिपदिकसंज्ञा सुब्लुक् च इत्यादि सर्वं विधाय कु उष्ट्र इत्यत्र सवर्णदीर्घे सति तत्र किं भवति, कूष्ट्रः इत्येव। कूष्ट्रः कः तर्हि, राजा भवति कूष्ट्रः। उष्ट्रः तत्र बहुव्रीहि समासाश्रयणात् अन्यपदार्थप्रधानत्वात् राजः कूष्ट्रः भवति। समीचीनं। यदि तु अत्रापि तत्र तत्पुरुषसमासः आश्रीयेत, नाम कुत्सितः उष्ट्रः, तर्हि तु कदादेशः भविष्यति। तर्हि कथम् अत्र उदाहरणं लप्स्यते, कदुष्ट्रः, यथा कदश्वः कदन्नम् इति साधितं, तद्वत् कदुष्ट्रः, एषः कदुष्ट्रः वर्तते इति। अतः एवं तत्र विशिष्टाः एते प्रयोगाः भवन्ति। अपि च यदि वयं अत्र अश्वविषये अपि यदि बहुव्रीहिं कुर्मः तर्हि तत्रापि कदादेशः न भविष्यति। यथा कुत्सितः अश्वः यस्य राज्ञः सः राजा कु अश्व, तदनन्तरं तत्र यण् भविष्यति क्वश्वः, तत्र कदादेशः न भविष्यति। कु अश्व इत्यवस्थायां यणादेशे सति क्वश्वः, एषः राजा क्वश्वः वर्तते। एवमेव कुत्सितम् अन्नं यस्य सः क्वन्नः, कु अन्न क्वन्नः इति तत्र उदाहरणम् अस्माभिः साधयितुं शक्यते। अतः एतत् सर्वमपि विवक्षाधीनं, कुत्र बहुव्रीहि क्व च कर्मधारयः इत्यादि स्वीकर्तव्यम्। समीचीनम्। अग्रे वार्तिकं वर्तते, त्रौच। त्रौच इति त्रिशब्दस्य मूलशब्दस्य प्रकृतेः अनुकरणं विधाय निर्देशार्थम् अत्र त्रौ इति उक्तम् अस्ति। नाम त्रिशब्दे परे कदादेशः वक्तव्यः इत्यर्थः इति कथयति व्याख्याता। नाम त्रिशब्दे परतः कदादेशः वक्तव्यः। किम् उदाहरणं दीयते, कुत्सितास्त्रयः कत्त्रयः नाम एते त्रयः कुत्सिताः वर्तन्ते। त्रिशब्दः नित्यबहुवचनान्तः खलु। अतः कुत्सितास्त्रयः इति तत्र कुगतिप्रादयः इति समासः, प्रातिपदिकसंज्ञा सुब्लुक् इत्यादि सर्वं कृत्वा तत्र कु त्रि इति लभ्यते। तत्र कु इत्यस्य स्थाने कदादेशः कद् त्रि चर्त्वात् दकारस्य स्थाने तकारः
अतः कत्रि इत्यवस्थायां स्वादिकार्यैः तत्र कत्त्रयः, यथा त्रयः इति प्रयोगः अस्माभिः पूर्वं साधितः तद्वत् अत्रापि भवति। जसि परतः अस् इति अवशिष्यते। अतः त्रेः तत्र विशिष्टां व्यवस्थां नाम का स्थितिः लभ्यते? कत्रि जस्, जसः किम् अवशिष्यते? अस् इति अवशिष्यते, एवं खलु? यतः नित्यबहुवचनान्तः एषः प्रयोगः। अतः कत्रि अस् इत्यवस्थायां त्रेः त्रयस् आदेशेन भाव्यं वा? एवमेव खलु? अन्यथा त्रि अस् इत्यवस्थायां यण् स्यात्, त्र्यस् इति स्यात्, तत्तु न भवति। अतः त्रयसादेशे सति तत्र कत्त्रयः, त्रयस्त्रयः इति द्रष्टव्यं। कत्त्रयस् इति अस्ति तर्हि तु तत्र जस्यः लब्धः तस्य लोपः खलु स्यात्। अतः त्रयः इति शब्दव्यवस्था अत्र स्मर्तव्या। आं नैव, अत्र त्रयसादेशः प्रसङ्गः नास्ति, अत्र तु त्रिशब्दात् जस् अस्ति खलु। कत्रि इति खलु अस्माकं सविधे लब्धं। कत्रि इत्यस्मात् शब्दात् जस् प्रत्ययः, समीचीनं। हरयः इति रूपं यथा साधयामः खलु, तद्वत् तावदेव। जसि परतः गुणः भवति जसि च इत्यनेन। कत्रे अस् अयादेशः, कत्त्रय अस्, कत्त्रयस् सस्यरूपे विसर्गे कत्त्रयः इति रूपं सिद्ध्यति, समीचीनं। व्याख्याताग्रे किं कथयति? उत्तरपदस्य अजादित्वाभावाद् वचनं सत्यं। त्रि इति पदं यद्वर्तते खलु, तस्य उत्तरपदत्वं नास्ति, नाम उत्तरपदत्वम् अस्ति परन्तु अजादित्वं नास्ति। अतः कोः कत्तत्पुरुषे चीत्यनेन तत्र कदादेशः कोः न सिद्ध्यति इति कृत्वा इदं वार्तिकम् उक्तम्। एतावान् विशेषः एतत् सूत्रगतः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च समासाश्रयविधिप्रकरणस्य एषः 20 पाठः अपि समाप्तिं गतः। इतः अग्रे पठिष्यामः। सर्वेभ्यः श्रोतृभ्यः नमः।